श्रीगुरुभ्यो नमः। ॐ नमो नारायणाय। नारायणीयम् अथ षट्पञ्चाशत्तमं दशकम्। रुचिरकम्पितकुण्डलमण्डलसुचिरमीशननर्थितपन्नगे अमरताडितदुन्दुभिसुन्दरं वियति गायति दैवतयवते। नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतं परिमथन् पदपङ्करुहाचिरं व्यहरताः करताल मनोहरम् त्वदवभग्नविभुग्नफणागणे गलितशोणितशोणितपाथसि फणिपताववसीदति सन्नतास्तदबलास्तव पादयोः आयुसुरैव चिराय परिश्रुतत्वदनुभावविलीनहृदोहिताः मुनिभिरप्यनवाप्यपथैस्तवैर्नुनुरीश भवन्तव यन्त्रितम् फणिवधूगणभक्तिविलोकन प्रविकसत्करुणाकुलचेतसा फणिपतेर्भवताच्युत जीवितस्त्वयि समर्पितमूर्तिरवानमत् रमणकं व्रजवारिधिमध्यगं फणिरिपूर्ण करोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतेर्निरगादुरगैः समम् फणिवधूजनदत्तमणिव्रजज्वलितहारदुकूलविभूषितः तटगणैः समगता स्वजनैर्दिवसावदौ निशिपुनस्तमसा व्रजमन्दिरं व्रजितुमक्षमयेव जनोत्तरे स्वपिति तत्र भवच्चरणाश्रये दवकृतानुररुन्ध समन्ततः प्रबुधितानथ पालय पालयेत् व्यदयदात्तरवान् पशुपालकान् प्रभुतितानथ पालय पालयेत्युदयदार्तरवान् पशुपालकान् अवितुमाशु पपाथ महानलम् किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैमुदितैर्विभो हर हरे दुरितैः सह मेघदान इति श्रीमन्नारायणीये कालीयगर्वशमनं तथा भगवदनुग्रहं चेति षट्पञ्चाशत्तमं दशकं समाप्तम्। नारायण किल गुरो भगवन्नमस्ते।